इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रधानमन्त्री कृषक सम्मान निधेः 17 भागांशरूपेण 20,000,कोटिरूप्यकाणि लाभार्थिभ्यः प्रदत्तवान्। भारत अमेरिका देशयोः मध्ये महत्वपूर्णोदीयमान प्रौद्योगिकी विषये चर्चा जाता। देशद्वयं महत्वपूर्ण प्रौद्योगिकक्षेत्रेषु सहभागितां करिष्यतः। देशानाम् आर्थिकस्थितेः आकलनं कर्तृणा फिच इत्यनेन समवायेन वर्तमान वित्तवर्षाय भारतस्य सकलगृह्योत्पादस्य अनुमानं प्रतिशतं सप्तमितात् समेध्य 7.2% कृतम्। भारतीय चलच्चित्र निर्मात्रे विनोद गनात्रा इत्यस्मै नेल्सन मण्डेला लाइफटाइम अचीवमेंट अवार्ड इति सम्मानः प्रदत्तः। अपि च तोमरक्षेपकः नीरज चोपड़ा अद्य फिनलैण्डस्य तुर्कुनगरे पावो नूरमी क्रीडाङ्गणे विश्व एथलेटिक्स कॉन्टिनेंटल टूर इति स्पर्धायां प्रतिभागं करिष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य वाराणसी नगर्यां प्रधानमन्त्री किसान सम्मान निधि योजनान्तर्गतं 20,000,कोटिरूप्यकाणां 17तमं देयराशिं लाभार्थिभ्यः प्रदत्तवान्। देयराशेः धनं प्रत्यक्षतया 26,00,000,000 लाभार्थी कृषकाणां वित्तकोषेषु सम्प्रेषितम्। एतस्मिन् कार्यक्रमावधौ श्री मोदी स्वयं साहाय्य समूहानां 30,000,000 महिलाभ्यः कृषि सखी इत्यस्यान्तर्गतं प्रमाणपत्राण्यपि वितरितवान्। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायं दशाश्वमेधघट्टे गंगा आरार्तिक्यां समुपस्थितो भविष्यति। अनन्तरं प्रधानमन्त्री काशी विश्वनाथ देवालये पूजां दर्शनं च करिष्यति। श्वः प्रातः प्रधानमन्त्री बिहारस्य राजगीरस्थले नालन्दायाः भग्नावशेषाणाम् अवलोकनार्थं गमिष्यति। तदनन्तरम् असौ नालन्दा विश्वविद्यालयस्य परिसरस्यापि उद्घाटनं विधास्यति। अत्रावसरे प्रधानमन्त्री तत्र एकां जनसभाम् अपि सम्बोधयिष्यति। राष्ट्रीय सुरक्षा परामर्शदः अजीत डोभालः नवदिल्ल्याम् अमेरिकीय समकक्षेण जैक सुलिवान इत्यनेन सह उदीयमान प्रौद्योगिकी क्षेत्रस्य द्वितीय उपवेशनस्य अध्यक्षतां कृतवान्। गतदिने आयोजिते उपवेशने अजीत डोभालः जैक सुलिवान च आगामी राजनीतिक प्रौद्योगिक अनुबन्धस्य दृष्टिकोणं निर्धारितवन्तौ। अमेरिकया पुनरेकदा उक्तं यत् अमेरिकीय सुरक्षा परामर्शदः जैक सुलिवान इत्यस्य भारत यात्राया देशद्वयस्य मिथः सुदृढ सहभागिता अतोपि प्रबला भविष्यति। अनेन समृद्ध हिंद प्रशांत क्षेत्रस्य निर्माणः भविष्यति। अमेरिकीय राष्ट्रपति निवासे वार्ताहरान् सम्बोधयन् राष्ट्रीय सुरक्षा संवाद परामर्शदः जॉन किर्बी अवोचत् यत् भारतम् अमेरिका च सर्वतो प्राचीनौ लोकतन्त्रराष्ट्रौ विद्येते। अपि च देशद्वयस्य मैत्री अप्रतिमा वर्तते। तेन अमेरिकायाः राष्ट्रीय सुरक्षा परामर्शदः भारतयात्रा विषये उक्तं यत् यात्रायाः उद्देश्यं देशद्वयस्य मध्ये प्रमुखक्षेत्राणां विस्तारः वर्तते। देशानाम् आर्थिकस्थितेः आकलनं कर्तृणा फिच इत्यनेन समवायेन वर्तमान वित्तवर्षाय भारतस्य सकलगृह्योत्पादः अर्थात् जीडीपी इत्यस्य वृद्धेः अनुमानं प्रतिशतं सप्तमितात् समेध्य 7.2% कृतम्। फिच इत्यनेन समवायेन उपभोक्तृव्यये उत्कर्षं निवेशे च वृद्धिं निध्याय प्राक्तन अनुमाने संशोधनं विहितम् अस्ति। आकलनकर्तृसमवायेन अद्य प्रख्यापिते वैश्विकार्थिक आकलन प्रतिवेदने ऐषमः वित्तवर्षाय वैश्विक वृद्धिदरानुमानम् अपि समेधितम्। प्रतिवेदनस्य अनुसारं यूरोपीयार्थव्यवस्थायां वृद्धेः संभावना एधितास्ति।
चीनदेशं विहाय विश्वस्य समेधमानविपणौ क्षेत्रीयावश्यकतायां वृद्धिः द्रष्टुं शक्यते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। वैश्विको ख्यातिप्राप्त चलचित्र निर्मात्रे विनोद गनात्रा इत्यस्मै तदीय योगदानाय दक्षिण अफ्रीकायाः नेल्सन मंडेला लाइफ टाइम अचीवमेंट अवार्ड इति सम्मानः प्रदत्तः। असौ प्रथमः भारतीयः संवृत्तः येन अयं पुरस्कारः प्राप्तः। बालचलचित्रे उल्लेखनीय योगदानाय सप्तमे नेल्सन मंडेला बालचलचित्र महोत्सवे सः अनेन प्रतिष्ठित पुरस्कारेण सम्मानितः। विनोद गनात्रा 26 राष्ट्रीय अन्ताराष्ट्रीय पुरस्कारैः सभाजितः अस्ति। दूरदर्शने प्रसारिताय बेंगन राजा इति बालकार्यक्रमाय असौ जानकीनाथ गौड पुरस्कारेण अपि सम्मानितो वर्तते। केन्द्रीय गृहमन्त्रिणा अमित शाहेन उक्तं यत् केन्द्र प्रशासनं मणिपुरस्य समेषां जनानां सुरक्षां सुनिश्चेतुं पूर्णतया प्रतिबद्धमस्ति। मणिपुरे सुरक्षास्थितेः समीक्षायै नवदिल्ल्यां सम्पन्ने उच्चस्तरीयोपवेशने गृहमन्त्री अवोचत् यत् गृहमन्त्रालयः शीघ्रं मैतेई अथ कुकी समूहाभ्यां सह संवादं करिष्यति, येन उभयोः पक्षयोः मिथः मतभेदः अपाकरिष्यते। केन्द्रीय गृहमन्त्रिणा मणिपुरे सुखशान्तिप्रवर्तनाय रणनीतिकरूपेण केन्द्रीयबलानां नियुक्तिः सबलं प्रतिपादिता। तेनोक्तं यत् आवश्यकता विद्यते सति सुरक्षाबलानां नियुक्तौ वृद्धिमपि विधास्यते। श्रीशाहेन हिंसाचरणस्य रूपरेखा निर्माणकर्तॄन् विरुध्य कठोरकार्याचरणस्य अपि निर्देशः प्रदत्तः। सममेव उक्तं यत् केन्द्रप्रशासनं मणिपुरे सुरक्षा दृढयितुं सक्रियरूपेण साहाय्यं विदधाति। प्रधानमंत्री नरेन्द्र मोदी 10 अन्ताराष्ट्रीय योग दिवस समारोहे जून मासस्य 11 दिने श्रीनगरे सहभागं करिष्यति। अस्मिन् वर्षे अन्ताराष्ट्रीय योग दिवसस्य विषयः वर्तते स्वस्मै समाजाय च योगः। केन्द्रीय आयुष मंत्री प्रतापराव जाधवः अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् अवोचत् यत् विगतेषु वर्षेषु लक्षशो जनानाम् उत्साहपूर्ण सहभागितया समुदायेषु योगस्य प्रबल प्रभावः दृष्टः। अत्रावसरे तेन दृष्टबाधितजनानां सौविध्याय ब्रेल लिप्यां सामान्य योग प्रोटोकॉल पुस्तकस्य विमोचनं कृतम्। तेन योग विषये प्रोफेसर आयुष्मान कॉमिक इत्यस्य अपि लोकार्पणं कृतम्। इदं पुस्तकं बालेभ्यः रुचिपूर्वकं योगाभ्यासे साहाय्यं करिष्यति। ऋतुविज्ञान विभागेन उत्तर पश्चिम पूर्व भारतस्य कतिपय क्षेत्रेषु निदाघतापे अपचितिः अनुमितास्ति। आकाशवाण्याः वार्ताः प्रभागेन सह संवादे केन्द्रीय ऋतुविज्ञान विभागस्य वैज्ञानिकः सोमासेन रॉयः उक्तवती यत् पश्चिम विक्षोभस्य अन्तर्गतं पञ्जाबस्य हरियाणायाः च क्षेत्रेषु चक्रवातेन उष्णतायां नैयून्यस्य सम्भावना विद्यते। तया उक्तं यत् आगामि 2-3 दिनेषु पश्चिम बंगालस्य उपहिमालयीय क्षेत्रे अथ देशस्य पूर्वोत्तर क्षेत्रेषु प्रबलवृष्टिः प्रवर्तिता भविष्यति। प्रधानमंत्री नरेन्द्र मोदी ग्राम पंचायत प्रमुखेभ्यः आग्रहं कृतवान् यत् ते योगस्य परिपक्वधान्यानां च प्रसारं कृत्वा समग्र स्वास्थ्यं जनान्दोलनत्वेन विधातुं कार्यं कुर्वन्तु। ग्राम प्रधानेभ्यः लिखिते पत्रे प्रधानमन्त्रिणा प्रोक्तं यत् पंचायत परिसरेषु विद्यालयेषु आंगनवाड़ी स्थानेषु सामुदायिक स्वास्थ्य केन्द्रेषु च योगाधारित कार्यक्रमाणां योजनं जनेभ्यः युवभ्यश्च स्थायी रूपेण चिन्तारहित जीवनशैलीं स्वीकर्तुं प्रेरयिष्यति। तोमरक्षेप स्पर्धायाम् ओलम्पिक विजेता विश्वविजेता च नीरज चोपड़ा अद्य फिनलैंडस्य तुर्कनगरे पावोनुराम क्रीडाङ्गणे विश्व एथलेटिक्स कॉन्टिनेंटल टूर इति स्पर्धायां प्रतिभागं करिष्यति इति वार्ताः।